ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ गं गणपतये नमः। ॐ ऐं सरस्वत्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ ऐं हिरण्यवर्णां हरिणीं ऐं कायेयीलाह्रीं सुवर्णरजतस्रजां क्लीं हसकहलह्रीं चन्द्रां हिरण्मयीं लक्ष्मीं सौः सकलह्रीं जातवेदो महावः ऐं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ ह्रीं तां महावः जातवेदो ऐं कायेयीलाह्रीं लक्ष्मीमनपगामिनीं क्लीं हसकहलह्रीं यस्यां हिरण्यं विन्देयं सौः सकलह्रीं गामश्वं पुरुषानहं। ह्रीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ श्रीं अश्वपूर्वां रथमध्यां ऐं कायेयीलाह्रीं हस्तिनादप्रबोधिनीं क्लीं हसकहलह्रीं श्रियं देवीमुपह्वये सौः सकलह्रीं श्रीर्मा देवीर्जुषतां। श्रीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद।
श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ क्लीं कां सोऽस्मितां हिरण्यप्राकारां ऐं कायेयीलाह्रीं आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं क्लीं हासकहलह्रीं पद्मे स्थितां पद्मवर्णां सौः सकलह्रीं तामिहोपह्वये श्रियं क्लीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ वद वद चन्द्रां प्रभासां यशसा ज्वलन्तीं ऐं कायेयीलाह्रीं श्रियं लोके देवजुष्टामुदारां क्लीं हसकहलह्रीं तां पद्मिनीं ईं शरणमहं प्रपद्ये सौः सकलह्रीं अलक्ष्मीर्मे नश्यतां त्वां वृणे वद वद ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि। श्रीं ॐ वाग्वादिनी आदित्यवर्णे तपसोऽधिजातो ऐं कायेयीलाह्रीं वनस्पतिस्तव वृक्षोऽथ बिल्वः क्लीं हसकहलह्रीं तस्य फलानि तपसा नुदन्तु सौः सकलह्रीं मायान्तरायाश्च बाह्या अलक्ष्मीः वाग्वादिनी ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः।
ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि श्रीं ॐ ऐं उपैतु मां देवसख ऐं कायेयीला ह्रीं कीर्तिश्च मणिनासः क्लीं हसकहलह्रीं प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् सौः सकलह्रीं कीर्तिमृद्धिं ददातु मे ऐं ॐ श्रीं दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि श्रीं ॐ सौः क्षुत्पिपासामलां ज्येष्ठां ऐं कायेयीला ह्रीं अलक्ष्मीं नाशयाम्यहं क्लीं हसकहलह्रीं अभूतिमसमृद्धिं च सौः सकलह्रीं सर्वां निर्णुद मे गृहात् सौः ॐ श्रीं दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभां ददासि श्रीं ॐ हंसः गन्धद्वारां दुराधर्षां ऐं कायेयीला ह्रीं नित्यपुष्टां करीषिणीं क्लीं हसकहलह्रीं ईश्वरीगुं सर्वभूतानां सौः सकलह्रीं तामिहोपह्वये श्रियं हंसः ॐ श्रीं दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः।
ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ आं मनसः काममाकूतिम् ऐं काये ईलाह्रीं वाचः सत्यमशीमही क्लीं हासकाहलह्रीं पशूनां रूपमन्नस्य सौः सकलह्रीं मयि श्रीः श्रयतां यशः आं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ ह्रीं कर्दमेन प्रजाभूता ऐं काये ईलाह्रीं मयि सम्भव कर्दमा क्लीं हासकाहलह्रीं श्रियं वासय मे कुले सौः सकलह्रीं मातरं पद्ममालिनीं ह्रीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ क्रों आपसृजन्तु स्निग्धानि ऐं काये ईलाह्रीं चिक्लितवसमे गृहे क्लीं हासकाहलह्रीं निजदेवीं मातरं सौः सकलह्रीं श्रियं वासय मे कुले क्रों ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ क्लीं
आर्द्रां पुष्करिणीं पुष्टिम् ऐं काये ईलाह्रीं पिङ्गलां पद्ममालिनीं क्लीं हसकहलह्रीं चन्द्रां हिरण्मयीं लक्ष्मीं सौः सकलह्रीं जातवेदो महावः क्लीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ श्रीं आर्द्रां यः करिणीं यष्टिम् ऐं काये ईलाह्रीं सुवर्णां हेममालिनीं क्लीं हसकहलह्रीं सूर्यां हिरण्मयीं लक्ष्मीं सौः सकलह्रीं जातवेदो महावः श्रीं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ हुं तां जातवेदो ऐं काये ईलाह्रीं लक्ष्मीमनपगामिनीं क्लीं हसकहलह्रीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वान् सौः सकलह्रीं विन्देयं पुरुषानहं हुं ॐ श्रीं दारिद्र्यदुःखभयहारिणिका सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ श्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्त्यै स्मृता मतिमतीव शुभां ददासि श्रीं ॐ स्वाहा यः शुचिः प्रयतो भूत्वा ऐं काये ईलाह्रीं जुहुयादाज्यमन्वहं क्लीं
हासकहलह्रीं श्रियः पञ्चदशर्चं च सौः सकलह्रीं श्रीकामः सततं जपेत् स्वाहा ॐ श्रीं दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता श्रीं ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः ॐ शान्तिः शान्तिः शान्तिः।